ॐ वक्रतुण्डमहाकायकोटिसूर्यसमप्रभा निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा श्रीमहागणाधिपतये नमो नमः श्रीदेवी नवरात्रि करिष्ये प्रथमा शैलपुत्रीति द्वितीया ब्रह्मचारिणी तृतीया घंटेति कूष्माण्डेति चतुर्धिकी स्कन्दमातेति षष्ठा कात्यायनेति च सप्तमा कालरात्रि च अष्टमा चेति भैरवी नवमा सर्वसिद्धिश्चात् नवदुर्गाः प्रकीर्तिताः प्रथमं त्रिपुरसुन्दरी अष्टोत्तरम् ॐ त्रिपुरसुन्दर्यये नमः ॐ कल्याण्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ मायायै नमः ॐ त्रिपुरसुन्दर्यये नमः ॐ सुन्दर्यये नमः ॐ सौभाग्यवत्यय नमः ॐ क्लीङ्कार्यय नमः ॐ सर्वमङ्गलायै नमः ॐ ह्रीङ्कार्यै नमः ॐ स्कन्दजनन्यै नमः ॐ पराय नमः ॐ पञ्चदशाक्षर्यै नमः ॐ त्रिलोक्यै नमः ॐ मोहनाधीशायै नमः ॐ सर्वेश्यै नमः ॐ सर्वरूपिण्यै नमः ॐ सर्वसङ्क्षोभिण्यै नमः ॐ पूर्णायै नमः ॐ नवमुद्रेश्वर्यै नमः ॐ शिवायै नमः ॐ अनङ्गकुसुमाय नमः ॐ ख्यातायै नमः ॐ अनङ्गाय नमः ॐ भुवनेश्वर्यै नमः ॐ जप्यायै नमः ॐ स्तव्यायै नमः ॐ श्रुत्यै नमः ॐ नित्यायै नमः ॐ नित्यक्लिन्नायै नमः ॐ अमृतोद्भवायै नमः ॐ मोहिन्यै नमः ॐ परमायै नमः ॐ आनन्ददाय नमः ॐ कामेश्यै नमः ॐ तरुणायै नमः ॐ कलायै नमः ॐ कलावत्यै नमः ॐ भगवत्यै नमः ॐ पद्मरागकिरीटिन्यै नमः ॐ सौगन्धिन्यै नमः ॐ सरिद्वेण्यै नमः ॐ मन्त्रिण्यै नमः ॐ मन्त्ररूपिण्यै नमः ॐ तत्त्वत्रयै नमः ॐ तत्त्वमय्यै नमः ॐ सिद्धायै नमः ॐ त्रिपुरवासिन्यै नमः ॐ श्रियै नमः ॐ मध्यै नमः ॐ महादेव्यै नमः ॐ कौळिन्यै नमः ॐ परदेवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वसिन्यै नमः ॐ सर्वेस्यै नमः ॐ सर्वमातृकायै नमः ॐ विष्णुस्वश्रेयसे नमः ॐ देवमात्रे नमः ॐ सर्वसम्पत्प्रदायिन्यै नमः ॐ किङ्कर्यै नमः ॐ मात्रे नमः ॐ गीर्वाण्यै नमः ॐ सुरापानासुमोदिन्यै नमः ॐ आधारायै नमः ॐ हितपत्निकायै नमः ॐ स्वाधिष्ठानसमाश्रयायै नमः ॐ अनाहताब्जनिलयायै नमः ॐ मणिपूरसमाश्रयायै नमः ॐ आज्ञायै नमः ॐ पद्मासनासीनायै नमः ॐ विशुद्धस्थलसंस्थितायै नमः ॐ अष्टत्रिंशत्कलामूर्त्यै नमः ॐ सुषुम्नायै नमः ॐ चारुमध्यमायै नमः ॐ योगेश्वर्य नमः ॐ मुनिध्येयाय नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्रचूडायै नमः ॐ पुराणागमरूपिण्यै नमः ॐ ॐकारादय नमः ॐ महाविद्यायै नमः ॐ पञ्चप्रणवरूपिण्यै नमः ॐ भूतेश्वर्यै नमः ॐ भूतमयै नमः ॐ पञ्चाशत्वर्णरूपिण्यै नमः ॐ षोडसंन्यासमहाभूषाय नमः ॐ क्ष्यै नमः ॐ दशमातृकाय नमः ॐ आधारशक्त्यै नमः ॐ तरुण्यै नमः ॐ लक्ष्म्यै नमः ॐ त्रिपुरभैरव्यै नमः ॐ शाम्भव्यै नमः ॐ सच्चिदानन्दाय नमः ॐ सच्चिदानन्दरूपिण्यै नमः ॐ माङ्गल्यदायिन्यै नमः ॐ मान्यायै नमः ॐ सर्वमङ्गलकारिण्यै नमः ॐ योगलक्ष्म्यै नमः ॐ भोगलक्ष्म्यै नमः ॐ राज्यलक्ष्म्यै नमः ॐ त्रिकोणगायै नमः ॐ सर्वसौभाग्यसम्पन्नायै नमः ॐ सर्वसम्पत्तिदायिन्यै नमः ॐ नवकोणपुरावासाय नमः ॐ बिन्दुत्रयसमन्वितायै नमो नमः इति बाल त्रिपुरसुन्दरी अष्टोत्तरम् सम्पूर्णम्